नतोऽस्मि। यः अस्माभिः किं चिन्तनं कृतमिति चेत् वर्णैकदेशाः ये सन्ति वर्णवयवाः ते वर्णग्रहणेन गृह्यन्ते वा न वा इति विचारः आरब्धः आसीत्। तत्र किमर्थमयं विचारः कर्तव्यः इति प्रश्ने पृष्टे समाधानमपि दत्तमासीत्। यथा तत्र समुदायाः उपदिष्टाः तथैव अवयवाः अपि उपदिष्टाः सन्ति इति कृत्वा समुदायस्य ग्रहणे सति अवयवस्य ग्रहणं भवति न वा इति प्रश्नः आयाति। अतः समुदायस्थस्य अवयवस्य अवयवग्रहणेन ग्रहणं भवति वा न वा इति प्रश्नः तत्र कृतः। तत्र प्रदीपः अपि चिन्तितः आसीत् कथं समुदायनिर्देशः कृतः वर्तते, कथम् अवयवनिर्देशः कृतः वर्तते इति। तत्र समुदायं निमित्तीकृत्य या संज्ञा विहिता सा अवयवे न अवतरति। पुनश्च अवयवं निमित्तीकृत्य यत् कार्यम् उक्तं तद् समुदाये न भवति इत्यपि विचारः कृतः। तत्र एकम् उदाहरणमपि दृष्टं, हयवरट् इत्यादिकं सर्वमपि तत्र यत्र यणादेशः भवति तत्र अनच्कः यः यकारः सः एव आदेश्यते, न तु अच् सहितः। तेन ज्ञायते यत् यत्र यस्य कार्यं विहितं तस्य तावदेव भवति इति। एतावत् अवगतम् इति भावयामि। एवं खलु? किमपि प्रश्नोऽयं नास्ति खलु अत्र? अवगतम् अवगतम् आचार्य। तर्हि अद्य इदानीम् अग्रे गच्छामः। यदि एवं वदामः वयं, कथं यद् समुदाये उक्तं कार्यं तत् समुदाये केवलं प्राप्नोति, तद् अवयवे न प्राप्नोति इति यदि अस्माभिः उच्यते, तर्हि इदानीं पश्यन्तु, यत्र एकारस्य स्थाने एकारे एच् संज्ञा वर्तते। एकारे एच् इति संज्ञा अस्ति, तदवयवे अकारे नास्ति। सम्यक्? कुतः इति समुदायस्य सा संज्ञा विहिता, न तु तदवयवस्य। तर्हि एकारे एच् इति संज्ञा वर्तते, न तु तदवयवभूत अकारे उत इकारे वा। तर्हि एकारस्य स्थाने आदिश्यमानः यः अयादेशः, एचोयवायावः इत्यनेन सूत्रेण एकारस्य स्थाने आदिश्यमानः यः अयादेशः सः केवलम् एकारस्य एव निवर्तकः स्यात् खलु, न तु अकार इकारयोः। प्रश्नः अवगतः वा? पश्यन्तु, इदानीम् एकारस्य स्थाने एचोयवायावः इत्यनेन सूत्रेण अयादेशः क्रियमाणः। अयादेशः एचः स्थाने विधीयते, तर्हि एच् इति संज्ञा तावत् एकारस्य केवलमस्ति, न तदवयवभूतयोः अकार इकारयोः। तर्हि अधुना किं स्यात्? एकारस्य केवलं निवृत्तिः स्यात् खलु, तदवयवभूतयोः अकार इकारयोः निवृत्तिः न स्यात् खलु इति आक्षेपः। तर्हि कथं तेषां निवृत्तिः इति प्रश्नः भवेत् इदानीं। सम्यक् वा? अवगतं वा? प्रश्नः अवगतः वा? आचार्य। अतः तत्र उच्यते सत्यम् एच् इति संज्ञा केवलस्य एकारस्य तावदेव वर्तते, तदवयवभूतयोः अकारैकारयोः नास्ति। परन्तु यदि एकारस्य ज्ञानं भवेत्, एकारस्य समुदायस्य यदि ज्ञानं भवेत्, तर्हि आदौ किं स्यात्? तदवयवभूतयोः ज्ञानं भवेत्। अर्थात् तत्र अकार इकारौ स्तः, परन्तु तस्य एच् इति संज्ञा नास्ति, तथापि नान्त्रियकत्वेन तस्य निवृत्तिः भवति। यदि अकार इकारयोः निवृत्तिः न स्यात्, तर्हि एकारस्यापि निवृत्तिः न स्यात्। अतः किं भवति? एकारस्य निवृत्तिः यदा भवति तदा नान्तरीयकत्वेन विद्यमानयोः अकार इकारयोः अवयवभूतयोरपि अवश्यं निवृत्तिः भवत्येव। यदि अवयवयोः निवृत्तिः नास्ति, तर्हि एकारस्यापि निवृत्तिः न स्यात्। तस्मात् किं क्रियते?
यदि अवयवाः न निवर्तन्ते तर्हि एकारसमुदायोऽपि नैव निवर्तेत इति कृत्वा नान्तरीयकतया किं क्रियते? अयादयः ये आदिश्यन्ते ते समुदायादेशाः यद्यपि तथापि किं कुर्वन्ति? अवयवस्यापि निवर्तकाः भवन्ति इति ज्ञायते। स्पष्टम्? आम् आचार्य। पङ्क्तिं पठामि। तत्र असत्यामपि एजादिसंज्ञायाम् येषाम् अवयवानाम् अवयवानाम् असत्यामपि एजादिसंज्ञायाम् अयादयः समुदायादेशाः अपि एवं वा अयादयः ये आदेशाः सन्ति ते अवयवादेशाः न अपि तु समुदायादेशाः। तर्हि यद्यपि ते समुदायादेशाः तथापि नान्तरीयकत्वात् अवयवान् निवर्तयन्ति। यदि अवयवानां निवृत्तिः न स्यात् तर्हि समुदायस्यापि निवृत्तिः भवितुं नार्हति इति कृत्वा नान्तरीयकत्वेन अवयवानां निवृत्तिं कुर्वन्ति। सम्यक् वा? पश्यन्तु, एवं स्थिते इदानीम् अग्रे किम् उच्यते इत्युक्ते अग्ने इन्द्र इति वर्तते। अग्ने इन्द्र। पश्यन्तु, अत्र एकारं निमित्तीकृत्य किं कार्यं प्राप्तम्? सन्धि अस्ति एचो यवयावः। एवम् अग्ने इन्द्र इत्यवस्थायाम् एकारं निमित्तीकृत्य समुदायकार्यम् एकारः इति समुदायः अ इ इति अवयवः। तर्हि समुदायकार्यं किं प्राप्तम्? एचोयवायावः इति कार्यम्। तदेव इदानीं तत्र एकारेण तदवयवयोः ग्रहणं भवति इति उच्यते चेत् अकारम् अथवा तु इकारं निमित्तीकृत्य किं कार्यं क्षम्यताम्, अकारं न इकारं निमित्तीकृत्य किं कार्यं प्राप्तं? परे एकारः अस्ति। दीर्घादेश। एवम् अकस्वर्णे दीर्घः इति सवर्णदीर्घः प्राप्तः। तर्हि अवयवं निमित्तीकृत्य अकस्वर्णे दीर्घः इति कार्यं प्राप्तं, सवर्णदीर्घकार्यम्। एकारं समुदायं निमित्तीकृत्य एचोयवायावः इति समुदायकार्यं प्राप्तम्। सम्यक् वा? तर्हि इदानीम् अत्र किं कर्तव्यम्? समुदायकार्यम् एचोयवायावः इति प्राप्तम्, अकस्वर्णे दीर्घः इति अवयवकार्यं प्राप्तं। तर्हि समुदायकार्ये अवयवकार्ये च प्राप्ते आदौ किं कर्तव्यम् इति चेत् तत्र अन्तरङ्गे कार्ये प्राप्ते बहिरङ्गस्य असिद्धत्वम् उच्यते इति कृत्वा आदौ अन्तरङ्गं कार्यं यद् भवति तदेव कर्तव्यम्। किमत्र अन्तरङ्गम् इति वक्तुं शक्यते वा? एचो यवयावः अन्तरङ्गम्। तस्मात् किमर्थम्? किमर्थम्? अकस्वर्णि दीर्घ अत्र अचिपरे अस्ति खलु आचार्य? अचिपरे एव अस्ति खलु उक्तम्? अतः सवर्णे अचिपरे। हा, सवर्णे अचिपरे। अत्र अपि अचिपरे एव उक्तमस्ति खलु एचो यवयावः मध्ये अपि। एवम् एवम्। तर्हि ते समानं, तत्र निमित्तं समानम् अस्ति द्वयोः। तर्हि अकस्वर्णि इत्यत्र एव एचो यवयावः इत्यस्य अपि किं वदामः निमित्तमस्ति। तेन एचो यवयावः अन्तरङ्गकार्यं भवति, अकस्वर्णि दीर्घः बहिरङ्गकार्यं भवति। पश्यन्तु, अत्र इदानीं कथम् उच्यते इत्युक्ते अन्तरङ्गबहिरङ्गभावः कथम् उच्यते नाम अवयवाः ये सन्ति अकार इकार इति अवयवौ यौ तयोः यदि ज्ञानं भवेत् तर्हि किञ्चित् अपेक्षितं वा? न अवगतम् आचार्य, प्रश्नः न अवगतं, क्षम्यताम्। पश्यन्तु, एकारः समुदायः अस्ति। तत्र समुदाये अकार इकार इति अवयवौ स्तः। यदि मया एकारस्य ज्ञानं प्राप्तव्यं तर्हि मह्यम् आदौ अवयवस्य ज्ञानं स्यात्। अकार इकारयोः ज्ञानं स्यात्। यदि अकार इकारयोः अवयवयोः ज्ञानमस्ति तर्हि केवलम् एकारः मया ज्ञातुं शक्यते, अर्थात् समुदायः ज्ञातुं शक्यते। सत्यम्?
आम् हा, यदि मया अवयवज्ञानं प्राप्तव्यम् अकार इकारयोः ज्ञानं यदि मया प्राप्तव्यं तर्हि मह्यम् अन्यत् किञ्चित् नापेक्षितम्। अर्थात् समुदायज्ञानार्थम् अवयवज्ञानम् अपेक्षितम्, अवयवज्ञानार्थम् अन्यत् किञ्चित् नापेक्षितम्। तर्हि समुदायः अन्यम् अपेक्षते, हा, अवयवः न अन्यम् अपेक्षते, अन्यं कमपि न अपेक्षते इति कृत्वा अत्र इदानीं प्रकृते अन्तरङ्गं कार्यं किं भवति? अवयवकार्यम्। अवयवाः अन्यं न अपेक्षन्ते इति कृत्वा तेषाम् अन्तरङ्गत्वं समुदायः किञ्चित् अपेक्षते इति कृत्वा तस्य बहिरङ्गत्वम् अधिकं किञ्चित् अपेक्षितम्। अवगतं वा? आम्। अत्र आचार्य तर्हि निमित्तानि भिन्नमस्ति अन्तरङ्ग बहिरङ्गस्य कृते। निमित्तमिति तदेव अधिकापेक्षम् अल्पापेक्षम् इत्येव। एवं, हा, अधिक अस्तु, आम्। अस्तु वा? तर्हि इदानीम् अत्र अग्ने इन्द्र इत्यवस्थायाम् अवयवकार्ये समुदायकार्ये च प्राप्ते अन्तरङ्गत्वात्, केवलम् अन्तरङ्गत्वं तावदेव न, अवयवानां केवलम् अन्तरङ्गत्वं तावदेव नास्ति, अपि तु साक्षात् चोदितत्वमपि अस्ति। साक्षात् चोदितत्वम् इत्युक्ते साक्षात् उक्तत्वम् अस्ति। तत्र अवयवाः एकारे अकार इकारयोः साक्षात् श्रवणं भवति खलु, अर्थात् ते उक्ताः खलु, तत्र श्रवणं भवति इत्यस्य आशयः मम तथा न, तत्र एकारे अकार इकारयोः साक्षात् कथनं कृतमस्ति, सम्यक् वा? तर्हि साक्षात् उक्ताः इति कृत्वा तत्र तेषां प्रत्यक्षत्वम् अस्ति अवयवानाम्। किम् अतः तेषाम् अवयवानाम् अन्तरङ्गत्वात् पुनश्च साक्षात् चोदितत्वात् प्रत्यक्षत्वात् च तेषाम् अकार इकार इति अवयवानां साक्षात् उक्ताः इति कृत्वा तेषां प्रत्यक्षत्वम् अस्ति, साक्षात् चोदितत्वम् अस्ति इति कृत्वा प्रत्यक्षत्वम्। तर्हि अवयवाः अन्तरङ्गाः पुनश्च साक्षात् उक्ताः प्रत्यक्षाः च सन्ति इति कृत्वा तेषां प्रत्यक्षत्वं च वर्तते इति कृत्वा अवयवं निमित्तीकृत्य यत् कार्यं प्राप्तं तदेव आदौ भवति इति ज्ञायते। कथम् अवयवानां प्रत्यक्षत्वम् इति प्रश्नः भवेत्। तत्र अवयवानां स्वातन्त्र्यं वर्तते, न अवयवाः परतन्त्राः। अवयवं विना समुदायज्ञानं न भवति इति कृत्वा अवयवानां स्वातन्त्र्यम् अस्ति। तर्हि अवयवानाम् आदौ अकारादि अवयवानामेव ज्ञानं भवति इत्यतः तेषां प्रत्यक्षत्वम् उच्यते। ज्ञातं वा? आम्। पश्यन्तु, अहं पङ्क्तिं पठामि एकवारम्। एवं अवयवानां स्थिते प्रत्यक्षत्वम्। अग्ने इन्द्र इत्यादौ यत्र अवयवकार्यं च प्राप्नोति समुदायकार्यं च, अवयवकार्यं सवर्णदीर्घः, समुदायकार्यम् अयादेशः प्राप्नोति, तत्र अन्तरङ्गत्वात् तत्र च साक्षात् चोदितत्वात् प्रत्यक्षत्वात् च अवयवकार्यप्रसङ्गः। तर्हि अत्र इदानीम् अग्ने इन्द्र इत्यादौ किं स्यात्? समुदायकार्यं न स्यात्, अपि तु अवयवकार्यं स्यात्। यदि अत्र सवर्णदीर्घः क्रियते तर्हि अनिष्टं किञ्चित् रूपं स्यात् अग्ने इन्द्र इत्यत्र, सम्यक् वा? आम्। अवयवकार्यं कृत्वा अनिष्टरूपम्। आम्। एवमेवम्। आम्। अग्रिमपङ्क्तिं पठामि। अवयव अवगतिपूर्वकत्वाद्धि समुदायावगमस्य, समुदायावगमः यदि स्यात् तर्हि अवयवज्ञानम् आदौ स्यात्। तर्हि अवयव अवगतिपूर्वकं समुदायज्ञानम्। अतः किं वदन्ति? अवयव अवगतिपूर्वकत्वात् हि समुदायावगमस्य समुदायकार्यं बहिरङ्गम्। ज्ञातं वा? कथम् अन्तरङ्ग बहिरङ्गभावः इति ज्ञातं वा?
कृपया एकवारं वदति वा पुनश्च आचार्य? हा पश्यन्तु अवयवज्ञानार्थम् अकार इकारयोः ज्ञानार्थं किञ्चित् नापेक्षितम् परन्तु समुदायज्ञानम् इति भवेत् तर्हि आदौ अवयवस्य अवगतिः स्यात् अवयवस्य ज्ञानं स्यात् सम्यक् वा अवयवस्य ज्ञानं यदि आदौ भवति तदनन्तरमेव किं भवति समुदायज्ञानं भवति तर्हि अवयव अवगतिपूर्वकं समुदायज्ञानम् अतः तस्य बहिरङ्गत्वम् अतः लिखन्ति अवयव अवगति पूर्वकत्वात् हि समुदायावगमस्य समुदायावगमः अवयव ज्ञानपूर्वकः एव भवति पूर्वकमेव भवति ज्ञानं समुदायावगमस्य समुदायकार्यं बहिरङ्गम् अतः समुदायकार्यं बहिरङ्गम् इत्यर्थः आं स्पष्टमस्ति अवगतम् आचार्य इदानीम्। आम् आम्। यदि एवं वदामः सर्वत्रापि तर्हि किं भवति अन्तरङ्गत्वात् किं स्यात् किं कार्यं स्यात् सर्वत्रापि इत्युक्ते अवयवकार्यमेव स्यात् अवयवकार्यं स्यात्। आम् सत्यं खलु समुदायकार्यं कुत्रापि तर्हि न स्यात् तर्हि समुदायकार्यस्य अनवकाशत्वं स्यात् खलु अयादीनाम् अनवकाशत्वं स्यात् खलु इति आक्षेपः एतावत् ज्ञातं खलु आम् आचार्य। अधुना किमुच्यते अत्र इति चेत् नास्ति एक अयादीनाम् अनवकाशत्वम् इति वक्तुं न शक्यते तस्यापि अवकाशः क्वचित् वर्तते कुत्र इति चेत् अग्ने आयाहि इत्यत्रैव कथम् इति वक्तुं शक्यते वा आचार्य अत्र अग्न आयाहिति इत्यत्र अवकाशः तु अस्ति यतोहि अग्न अनन्तरम् अकारः अस्ति आकारः अस्ति अत्र सन्धिः अस्ति किन्तु अकस्वर्णी दीर्घसन्धिः अत्र प्रसक्तिः अस्ति अस्ति खलु आम् अस्ति किन्तु अत्र लोपः जातः अस्ति मन्ये अहं लोपशाकल्यस्य अस्ति वा अत्र आम् न वा तर्हि अग्न आया अत्र सन्धि कृतं तु नास्ति अत्र आचार्य सत्यं तर्हि किं स्यात् अत्र प्रकृतिभावः अस्ति वा आचार्य तद् एवं प्रकृतिभावः भवति वा न वा इति चिन्तनीयम् अत्र लोपस्तु नास्ति वा तर्हि इदानीम् अत्र किं कार्यं प्राप्तम् इत्युक्ते अवयवकार्यमपि प्राप्नोति खलु अत्र अग्ने आयाहि एकारस्य श्रवणं न जायमानं सत्यं तावता लोपस्तु न जातः अस्ति तर्हि अग्ने आयाहि इत्यत्र अवयवकार्यमपि प्राप्तं समुदायकार्यमपि प्राप्तं तथा सति इदानीम् अत्र किं स्यात् अन्तरङ्गत्वात् अत्रापि किं स्यात् अवयवकार्यमेव स्यात् खलु परन्तु ते किं वदन्ति इत्युक्ते अग्ने आयाहि इत्यत्र अयादेशस्य अवकाशः वर्तते इति उच्यमानम् तत् कथं तर्हि इति इदानीं प्रश्नः अवगतः वा प्रश्नः अवगतः वा पुनरेकवारं वदतु पश्यन्तु इदानीम् अस्माभिः एतावत्पर्यन्तं किं चिन्तनं कृतम् इत्युक्ते एकस्मिन् स्थाने समुदाये समुदायकार्यमपि प्राप्नोति अवयवकार्यमपि प्राप्नोति सम्यक् वा तत्र इदानीम् अवयवकार्यमेव अन्तरङ्गमिति कृत्वा आदौ अवयवकार्यमेव क्रियते सम्यक् एतावत् खलु तत् चिन्तनम् इदानीम् एतावत्पर्यन्तम् अस्माभिः कृतम् तर्हि एवं यदि क्रियते सर्वत्रापि अवयवकार्यमेव क्रियते यदि तर्हि समुदायकार्यस्य कुत्रापि अवकाशः एव न स्यात् खलु तर्हि तत् कार्यं व्यर्थं स्यात् खलु एवं खलु तर्हि तस्य सर्वत्रापि अनवकाशत्वं वा इति चेत् न अयादीनां तु अवकाशः क्वचिद् वर्तते कुत्र इति चेत् अग्ने आयाहि इत्यत्र इति वदन्ति ते तर्हि कथम् अत्र अवकाशः इति मम प्रश्नः अयादिसन्धेः अवकाशः अत्र पूर्वं प्राप्तम् अग्नि इति अत्र एव जातं खलु आचार्य परन्तु तत्र तु अवयवकार्यं प्राप्नोति इत्यपि उच्यमानं खलु
पुनश्च अत्र अ आ अस्ति, अत्र कुत्र अस्ति पश्यन्तु, तस्य कृते? अग्नि आयाहि इति चिन्तयन्तु। अग्नि आयाहि इत्येव स्वीकुर्वन्तु। अग्नि। हा, अग्नि हा इकारः। हा, अत्र इदानीं यणादेशः प्राप्नोति खलु। आं प्राप्नोति। अग्नि आयाहि इति अवस्थायामेव चिन्तयामः। अग्ने इति मास्तु एकारः। अस्तु अस्तु अस्तु। अग्नि आयाहि इति वर्तते, इकारः वर्तते। मया इदानीं किम् उच्यमानमस्ति इत्युक्ते, मम आशयस्तु एकारः एव तत्र वर्तते, परन्तु एकारे अवयवः इकारोऽपि वर्तते खलु। आम् आम् अतः अहम् अग्नि इति वदन्ती अस्मि तावदेव। आमाम् अवगतम्। सम्यक् वा? तर्हि अग्नि आयाहि इत्यत्र इदानीम् इकारं निमित्तीकृत्य यणादेशः स्यात् खलु। स्यात् स्यात्। तर्हि कथमत्र उच्यते इदानीम् अयादीनामेव अत्र अयादीनाम् अत्र अवकाशः अस्ति इति कथम् उच्यते? आम्, अस्पष्टम् इदानीं न प्रश्नः। स्यात् खलु। आम् इति चेत् अत्र अग्रे तस्य समाधानं दीयते। नास्ति, तत्र अग्ने आयाहि इत्यत्र किमस्ति इत्युक्ते अयादीनाम् अवकाशः वर्तते इति वदन्ति ते। कथम् इति चेत् तत्र पश्यन्तु, अवयवस्य यणादेशः प्राप्तः। अवश्यं यणादेशे प्राप्ते इको यणचि इत्यनेन सूत्रेण अवश्यम् इकः यणादेशे प्राप्ते अयादेशविधिः आरभ्यते इत्यतः यणादेशस्य अयादेशः बाधकः भवति। येन न प्राप्ते यो विधिरारभ्यते स तस्य बाधकः भवति इति नियमः अस्ति। ज्ञातं वा? आं नियमः एकवारं स्पष्टं करोति वा आचार्य? हा, येन न अप्राप्ते यः विधिः आरभ्यते। अत्र नञद्वयमस्ति। येन न अप्राप्ते, नञद्वयं यत्र तत्र सः किं वदति? अवश्यं प्राप्तिं ज्ञापयति। सत्यं। तर्हि येन अवश्यं प्राप्ते यः विधिः आरभ्यते, येन अवश्यं प्राप्ते, येन इत्युक्ते प्रकृते इदानीम् अवयवकार्यं किं प्राप्तं? यणादेशः। तर्हि इको यणचि इत्यनेन सूत्रेण अवश्यं यणादेशे प्राप्ते किमारभ्यते? एचोयवायावः इति अयादेशविधिः आरभ्यते इति कृत्वा यणादेशस्य अयादेशः बाधकः भवति। ज्ञातम्? आम्। तर्हि किं भवति इदानीम् अत्र इति चेत्, सत्यम् अवयवकार्यमपि प्राप्तं, परन्तु तथापि समुदायकार्यं यदस्ति तद् अवयवकार्यस्य बाधकं भवति। अतः अग्नि आयाहि इत्यत्र अवश्यं किमस्ति? अयादेशस्य अवकाशः वर्तते इति साधितं। न केवलं येन न प्राप्तिन्यायेन तावदेव, इतोपि एकः मध्ये अपवादन्यायोऽपि वर्तते। मध्ये अपवादः यः, सः पूर्वत्र विद्यमानं विधिं बाधते, न तु तदनन्तरं विद्यमानं विधिम्। अत्र प्रकृते इदानीं यः यणादेशरूपः विधिः, सः मध्ये अपवादरूपः विधिः वर्तते। तर्हि सः पूर्वत्र विद्यमानं विधिं बाधते। पूर्वत्र विद्यमानं सूत्रमस्ति किम्? एचोयवायवः इति। सप्तसप्तति षष्ठाध्याये प्रथमपादे सप्तसप्ततितमं सूत्रम्। इदं सूत्रं तावत् किम्? अष्टसप्ततितमं वर्तते। तर्हि मध्ये अपवादः यः अस्ति सः पूर्वत्र विद्यमानं बाधते, न तु उत्तरत्र विद्यमानं। तर्हि यः अयम् अयादेशरूपः विधिः, सः यणादेशरूपं विधिं बाधते इति कृत्वा प्रकृते इदानीम् अग्नि आयाहि इत्यत्र अयादीनाम् अवकाशः वर्तते इति ज्ञायते। एतावत् स्पष्टम् इति भावयामि। एकवारं पङ्क्तिं पठामि, पश्यन्तु। अयादीनां तु अवकाशः अग्ने आयाहि इति। ननु अत्रापि यणादेशः अवयवस्य प्राप्नोति खलु। अत्रापि इदानीं यणादेशः स्यात् खलु अवयवस्य इकारस्य। चेत् येन न प्राप्त इति वा, मध्ये अपवादाः इति वा,
यणः एव अयादयः बाधकाः स्युः। एवं न्यायद्वयेन अत्र किं क्रियते इत्युक्ते समुदायस्य कार्यमेव अत्र प्राप्नोति इति ज्ञाप्यते। स्पष्टम्? आम् आचार्य। अग्रे तत्र यथा दधी इत्यत्र दधीन्द्र इत्यत्र दधि शब्दस्थ इकारः सवर्णदीर्घत्वं प्रतिपद्यते, एवमेव अकारस्थोऽपि प्रतिपद्येत। ज्ञातं वा किमपि? यथा दधि इन्द्र इत्यवस्थायाम् इकारस्य सवर्णदीर्घः प्राप्नोति, तथैव इदानीम् एकारस्थस्य इकारस्यापि स्यात् खलु सवर्णदीर्घत्वम्। एकारस्थ इकारस्य वा इति वा? हा, सत्यं सत्यम्। हा हा एकारे आम् आम्। समुदाये अवयवस्यापि ग्रहणमस्ति, तर्हि तत्र इकारोऽपि वर्तते। तर्हि तम् इकारं निमित्तीकृत्य परे पुनः इकारः अस्ति इति कृत्वा किं स्यात्? सवर्णदीर्घत्वं स्यात् खलु अत्र। इति चेत् किमुच्यते अत्र? ए ओङ् ऐ औच् इत्यत्र अवयवानां प्राधान्यं नास्ति। सत्यं खलु? ए ओङ् ऐ औच् इति समुदाये अवयवाः प्राधान्येन न निर्दिष्टाः। प्राधान्येन तेषाम् अनिर्देशात् किं नास्ति अत्र? यदवयवकार्यं तद् समुदाये नैव प्राप्नोति। ज्ञातं वा? पश्यन्तु, तत्र सवर्णदीर्घादिकं सर्वमपि यद्विहितं तत् प्रधानम् अकार इकारादिं सर्वमपि निमित्तीकृत्य विहितं, न तु गुणीभूतं अकारम् इकारं वा निमित्तीकृत्य। तर्हि अकस्वर्णे दीर्घः इत्यादि यत् कार्यं तत् प्रधानं निमित्तीकृत्य विहितम् इति कृत्वा अत्र ए ओ ऐ औ इत्यत्र गुणीभूते न प्राप्नोति। सम्यक् वा? आचार्य गुणीभूते इत्युक्ते तद् गुणभेदकाः तथैव वा अनुनासिक ते सर्वे? गुणभेदकाः इति न, क्षम्यतां, प्राधान्यम् अनन्तरं गौण गुणभूतत्वम् इति उच्यमानं, गौणम् इति उच्यमानम् अत्र। आमाम् अप्रधानम् अवगतम्। इत्यर्थः। आमाम् अप्रधान गौणत्वं तर्हि आम् एवम् एवम्। अवगतम्। तत्र यथा दधीन्द्र इत्यत्र दधिशब्दस्थ इकारः सवर्णदीर्घत्वं प्रतिपद्यते, एवम् एकारस्थोऽपि प्रतिपद्येत। सम्यक् वा? इति चेत् प्रत्याहारे ए ओङ् ऐ औच् इत्यत्र अवयवानां प्राधान्येन अनिर्देशात् इत्येवं ग्रहणपक्षाशङ्का बीजम् उपन्यस्तम्। ग्रहणपक्षे यः एवम् आक्षेपः कृतः आसीत्, ग्रहणपक्षे इत्युक्ते एकारेण तदवयवानां ग्रहणं भवति इति पक्षे यदुक्तम् आसीत् तदिदानीम् एतावत्पर्यन्तं चिन्तितम्। एतावत् स्पष्टम् इति भावयामि, एवं खलु? आम् आचार्य। तर्हि समुदायस्य ग्रहणम् एव न तु अवयवस्य। हा, एवं समुदायस्य ग्रहणं क्रियते चेत् दोषस्तु नास्ति, परन्तु इति चिन्तितम् एतावता। आम् एतावता चिन्तनम्। आमाम् अवगतम्। वा? अस्तु, एतावत् भवतु। इतोपि अग्रिमम् अस्ति, एतावत् स्पष्टं भवतु आदौ, अनन्तरम् अग्रिमं चिन्तयामः। अतः समयः जातः अस्ति इदानीं। अत्र किमपि प्रष्टव्यं नास्ति खलु? न तर्हि अद्य अत्र समापयामि। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरान्तोऽस्मि। अस्तु, धन्यवादः। धन्यवादः। धन्यवादः आचार्य। नमस्कारः आचार्य। शुभदिनं। प्रणाम।